तर्हि आरम्भं करोमि। आचार्य आम्। श्रीगुरुभ्यो नमः। श्रीशङ्कराचार्यनवावतारं विश्वेश्वरं विश्वगुरुं प्रणम्य वेदान्तशास्त्रश्रवणालसानां बोधाय कुर्वे कमपि प्रयत्नम्। नवमः श्लोकः ह्यः अर्धपरिमाणेन दृष्टः। नवमश्लोकः अस्ति अपिव्यापकत्वाद् हितत्वप्रयोगात् स्वतः सिद्धभावादनन्याश्रयत्वात् जगत्तुच्छमेतत् समस्तं तदन्यत् तदेकोपशिष्टः शिवः केवलोऽहम् इति। अत्र अपि शब्देन केचन हेतवः समुच्चीयन्ते। व्यापकत्वात् जगत्तुच्छं भवति, ब्रह्म सत्यम् इति परिवसन्नं भवति। ब्रह्म तुच्छं न भवितुम् अर्हति व्यापकत्वात्। एवमेव हि तस्य नित्यत्वं भावत्वं च सिद्धं चेत् कथं पुरुषार्थत्वम् इति आक्षेपे द्वितीयः हेतुः उपन्यस्यते हितत्वप्रयोगात्। अस्यैव सुखस्वरूपत्वं श्रुतिषु अवगम्यते। तस्मात् अयं सुखस्वरूपः दुःखाभावरूपोऽपि अयं भविष्यति इति कृत्वा अयं पुरुषार्थरूपः इति। तर्हि इतः परं कश्चन प्रश्नः क्रियते। स्वतः सिद्धभावात् इति हेतुना तस्य आक्षेपस्य प्रश्नस्य समाधानं च लभ्यते। तत् प्रविशामि। कः प्रश्नः? मोक्षे सुखं संवेद्यते वा न वा इति प्रश्नः क्रियते। विकल्प्य दूषणं क्रियते। मोक्षकाले सुखस्य अनुभवः अस्ति वा न वा इति। तत्र मोक्षे सुखं नानुभूयते इति यदि उच्यते तर्हि मोक्षस्य अपुरुषार्थत्वं स्यात्। मोक्षे सुखं नानुभूयते इति यदि उच्यते तर्हि मोक्षस्य अपुरुषार्थत्वं स्यात्। अस्तु, मोक्षे सुखम् अनुभूयते इति यदि उच्यते तर्हि तदानीं प्रश्नः कर्तव्यः, मोक्षदशायां सुखस्य अभिव्यञ्जकं किमपि न वर्तते चेत् अभिव्यञ्जकाभावे अपि सुखं संवेद्यते इति स्थितौ संसारदशायामपि सुखम् अनुभूयेत। संसारदशायां सर्वदा सुखम् अनुभूयेत, तदर्थम् अभिव्यञ्जकादि अपेक्षा न स्यात्। अतः मोक्षे सुखं संवेद्यते इति पक्षेपि दोषः अस्ति, न संवेद्यते इति इत्यस्मिन् पक्षेपि कश्चन दोषः वर्तते। तर्हि अस्य दोषस्य परिहारार्थं किं कर्तव्यं? ग्रन्थकाराः स्वयं समाधानं प्रयच्छन्ति। स्वतः सिद्धभावात्। स्वतः सिद्धस्वरूपत्वमस्ति इति। मोक्षे सुखं स्वतः सिद्धं। सुखं नाम आत्मैव। आत्मा एव सुखात्मकः, आत्मा च स्वप्रकाशः। तर्हि स्वप्रकाशः इति कृत्वा सुखं स्वयं प्रकाशते इत्यर्थः प्राप्यते। तदर्थम् अभिव्यञ्जकाद्यपेक्षा न वर्तते इति वक्तव्यम्। तर्हि अत्र पुनः प्रश्नः कर्तुं शक्यते, संसारदशायां तर्हि सुखस्य अनुभवः कुतो नास्ति? संसारदशायां किम् आत्मा स्वप्रकाशः न वा? स्वप्रकाश एव। आत्मा सर्वदापि स्वप्रकाशः। तर्हि संसारदशायां सुखात्मकः यः आत्मा वर्तते सः किमर्थं न संवेद्यते इति प्रश्नः क्रियते चेत् तस्य समाधानमस्ति, अविद्यारूपम् आवरणमस्ति, तस्मात् कारणात् स्वप्रकाशोऽपि अयं स्वप्रकाशः अपि अयम् आत्मा न संवेद्यते इति एतावान् विचारः ग्रन्थेऽस्मिन् उपनिबद्धो वर्तते। पंक्तिं पठामि, अर्थं पश्यामः। ननु मोक्षे सुखं संवेद्यते न वा नाद्यः तदानीं
तदानीं मोक्षदशायां देहेन्द्रियाद्यभावेन तद्भावात् सुखव्यञ्जकाभावात् सुखं न संवेद्यते इति। व्यञ्जकाभावेऽपि तत्संवेदनाभ्युपगमे सुखसंवेदनाभ्युपगमे संसारदशायामपि तथा प्रसंगात् संसारदशायामपि व्यञ्जकाद्यभावे सुखं संवेद्येत इति। न द्विति इदं तु न इष्टम्, इदम् इष्टापत्या वारितुं न शक्यते। संसारदशायां सर्वस्य अनुभवः अस्ति, अहं दुःखी इत्यनुभवो अस्ति, अतः इदम् इष्टापत्या वारयितुं न शक्यते। न द्वितीयः अपुरुषार्थत्वापत्तेः, यदि सुखस्य संवेदनं न स्यात् मोक्षदशायां तर्हि अपुरुषार्थत्वं स्यात्। कथं, कः पुरुषार्थः? सम्यक् एका पङ्क्तिरस्ति, न्यायमानस्यैव तस्य पुरुषार्थत्वात्। सुखं ज्ञायमानम् एव पुरुषार्थः। तादृशं सुखम् इच्छामि यत् न ज्ञायते, तादृशं सुखं कोऽपि न इच्छति। यद् अनुभोक्तुं न शक्यते तादृशं सुखं प्रयच्छामि इति कश्चित् वदति चेत् सः मास्तु तादृशं मम सुखं। यद् अनुभवयोग्यं तदेव सुखं मे प्रयच्छ इति सर्वोऽपि अभिलषति। अतः कः पुरुषार्थः? ज्ञायमानं सुखं पुरुषार्थः। यदि मोक्षदशायां सुखं न ज्ञायते तर्हि सः पुरुषार्थः अपि न स्यात्। तदेव ज्ञायमानस्यैव तस्य पुरुषार्थत्वात्। अतएव शर्करा तद्भोजिनोः इव इति वैष्णवं मन्यानाम् उद्गारः इति चेत्। एतावत्पर्यन्तं पूर्वपक्षः। अत्र किमस्ति? निन्दा क्रियते। रामानुज निन्दा इति मास्तु, रामानुजानां ये आक्षेपाः सन्ति तदाक्षेपः अत्र सङ्गृहीतः इति। तेषां कः आक्षेपः? विशिष्टाद्वैतिनां तेषां कः आक्षेपः? यः शर्करा सुखम् अनुभवति सः शर्करा न भवति, तस्माद् विलक्षणः भवति। तथैव यः मोक्षे सुखम् अनुभवति सः सुखादन्यः भवेत्। कथं सुखात्मकः आत्मा भवता उच्यते इति प्रधाना युक्तिः विशिष्टाद्वैतिनाम् अस्ति। शर्करा तद्भोजिनोः यथा भेदः तथा सुख तद्भोजिनोरपि भेदः वक्तव्यः इति। सुखस्वरूपत्वम् आत्मनो नास्ति इति प्रतिपादयन्ति विशिष्टाद्वैतिनः। तेषामयम् उद्गारः वैष्णवं मन्यानामयम् उद्गारः। ते वस्तुतः वैष्णवाः न, वयमेव वैष्णवाः, ते वैष्णवाः न। तेषाम् उद्गारः कः अस्ति? अयम् उद्गारः इति चेत् न, अयम् आक्षेपः तेषां चेत् तत्र समाधानं प्रयच्छामः। तदेव लिखन्ति स्वतःसिद्धभावादिति। स्वतःसिद्धभावात्, स्वतःसिद्धं स्वतःसिद्धत्वात् स्वप्रकाशत्वात् इत्यर्थः। तद् लिखन्ति स्वप्रकाशज्ञानरूपत्वात् इत्यर्थः। प्रश्नः तर्हि समानः। यद्यपि संसारदशायाम् स्वरूपत्वाद् आत्मा परमानन्दरूपतया न प्रथते, तथापि तत्त्वविद्यया अविद्यानिवृत्तौ स्वप्रकाशतया स्वयमेव परमानन्दरूपेण प्रकाशते इति न व्यञ्जकापेक्षा। पश्यन्तु, एवं चिन्तयन्तु। कश्चन अपवरके, कस्मिंश्चित् अपवरके दीपः स्थापितो वर्तते। तस्य दीपस्य आवरणं कृतं वर्तते वस्त्रेण केनचित्। तर्हि वस्त्रेण आवरणं कृतमिति कृत्वा दीपः न प्रकाशते इति मात्रेण दीपः अस्वप्रकाशः भवति वा, अप्रकाशकः भवति वा, तस्य स्वभावः अपगच्छति वा? न अपगच्छति। यदा तु तद आवरणस्य निवारणं क्रियते तदानीं स्वयमेव दीपः प्रकाशते। तदर्थं दीपान्तराद्यपेक्षा न वर्तते। तद्वदेव आत्मा, किञ्चित् आवरणं वर्तते, अविद्यारूपम् आवरणं, तद् यदा विद्यया निवृत्तं भवति तदानीं स्वयमेव आत्मा संवेद्यते, सुखं संवेद्यते इति वदामः। सम्पन्नं तर्हि। इदानीम् अपरः आक्षेपः क्रियते, ननु सुखस्य स्वप्रकाश ज्ञानरूपत्वेपि न आत्मरूपता। आत्मरूपता भवता किमुच्यते? आत्मा अद्वितीयः इत्यादि भवता वक्तुं न शक्यते। आत्मरूपता वक्तुं न शक्यते। सुखात्मक आनन्दात्मकस्य कस्यचित् चैतन्यस्य
भवता आत्मस्वरूपत्वं वक्तुं न शक्यते। किमर्थं तद् लिखन्ति, ज्ञानस्य धात्वर्थरूपतया क्रियात्वेन साश्रयत्वात्। ज्ञानम् इति ज्ञाधातोः निष्पन्नः शब्दः, धात्वर्थः अयं, धात्वर्थः क्रियारूपः, क्रिया च सापेक्षा भवति। तर्हि भवता कथम् अद्वितीयम् आत्मतत्त्वं निरूप्यते? अद्वितीयम् आत्मतत्त्वं नाम यस्य निरूपणार्थम् अन्यत् किमपि नापेक्षितं, स्वयं प्रकाशमानम् इत्यदि चिन्तनीयम्। परन्तु अधुना ज्ञानम् आत्मा इति वदन् भवान् ज्ञानस्य क्षम्यताम् आत्मनः किं सापेक्षत्वं निरूपयति। इदं सम्यक् न इति पूर्वपक्षिणाम् आशयः। इतोपि अपरा युक्तिः, अहं ज्ञानम् इति प्रतीतिर्नास्ति। जानामि इति प्रतीतेः ज्ञानम् अहमस्मि इति प्रतीतिर्भवति वा? न, ज्ञानवान् अहमस्मि इति। तर्हि ज्ञानमिति कश्चित् आत्मनः धर्मः गुणः भवतु, आत्मैव ज्ञानमिति कथं भवता निरूप्यते इति प्रश्नः। ननु सुखस्य स्वप्रकाश ज्ञानरूपत्वेपि न आत्मरूपता, ज्ञानस्य धात्वर्थरूपतया क्रियात्वेन साश्रयत्वात् जानामीति प्रतीतेः ज्ञानमहमस्मीत्यप्रतीतेश्च तथा च कथमद्वैतवादः। तर्हि साश्रयत्वम् आगतं चेत् ज्ञानापेक्षया अन्यत् किञ्चित् वक्तव्यं, तत् अनिरूप्य इदं निरूपयितुं न शक्यते इत्यर्थः आगतश्चेत् कथं भवता अद्वैतवादः प्रतिष्ठाप्यते इति अत्र समाधानं दीयते। श्लोके एव हेतुः उच्यते अनन्याश्रयत्वादिति। यत् साक्षात् अपरोक्षात् ब्रह्म य आत्मा सर्वान्तरः सत्यं ज्ञानम् अनन्तं ब्रह्म विज्ञानमानन्दं ब्रह्म इति श्रुतिः प्रमाणं भवति। मया स्वीयं मतं न उच्यते, श्रुत्या उच्यमानः अर्थः मया प्रतिपाद्यते। श्रुत्यादिषु ज्ञानस्वरूपत्वम् आत्मनः उक्तमिति मन्तव्यम्। तर्हि तत्र ज्ञानम् इत्यस्य धात्वर्थत्वे तत् कथं योजना क्रियते? ज्ञानं धात्वर्थः खलु, धात्वर्थं किं सापेक्षं भवति खलु, धात्वर्थः सापेक्षः भवति इत्यादि प्रश्नाः सन्ति चेत् तेषां समाधानम् अग्रिमायां पङ्क्तौ वर्तते। अन्तःकरणतादात्म्याध्यासेन च तद्वृत्तौ ज्ञानाध्यासात् जानामीति तदाश्रयत्वप्रतीतिः इति। पश्यन्तु, आत्मनः अंतःकरण तादात्म्याध्यासो वर्तते, तत् तादात्म्याध्यासादेव तद्वृत्तौ अंतःकरण वृत्तौ जानामि इति प्रतीतिर्भवति। तर्हि तत्र कः अर्थः? वृत्तिरूप ज्ञानवान् अहम् इत्येव अर्थः। अयम् अर्थः अबाधितः एव, बाधितः इति न वदामः, व्यवहारदशायाम् अयम् अर्थः समीचीनः एव इति। तर्हि यत्र ज्ञानमिति व्यवह्रियते तत् ज्ञानं स्वरूपज्ञानं न लोके। लोके यत्र ज्ञानपदप्रयोगः क्रियते तत् स्वरूपज्ञानं न, अंतःकरणवृत्त्युपरक्तं ज्ञानं तत्। तत्र अंतःकरणवृत्तेः एव उत्पत्तौ ज्ञानम् उत्पद्यते इति उपचारमात्रं क्रियते। इदमेव अत्र लिखन्ति। धात्वर्थत्वम् उत्पत्तिविनाशवत्वं च अंतःकरणवृत्तेरेव इति। तर्हि धात्वर्थः ज्ञानम् इति यः व्यवहारः, सः मुख्यः व्यवहारः कस्य? वृत्तेरेव, न तु ज्ञानस्य। ज्ञानस्य नित्यत्वात् इति वदामः। तदेव लिखन्ति, धात्वर्थत्वम् उत्पत्तिविनाशवत्वं च अन्तःकरणवृत्तेरेवेति ज्ञप्तिरूपमुख्यज्ञानस्य सर्वाधिष्ठानत्वेन अनन्याश्रयत्वाभावान् न द्वैतापत्तिः। अन्याश्रयत्वाभावात् न द्वैतापत्तिः। अन्यः कश्चन आश्रयः सापेक्षत्वं चेत् द्वैतं स्यात्। अस्य निरूपणार्थम् अन्यत् किमपि नापेक्षितम् इति कृत्वा सापेक्षः पदार्थः अयं न, आत्मा सापेक्षः पदार्थः न। तर्हि सापेक्षत्वं ज्ञानस्य उच्यते खलु, तत् किन्निष्ठं? वृत्तिनिष्ठं सापेक्षत्वम् इति वदामः। तेन ज्ञानसुखात्मकः आत्मा सत्यः, तद्भिन्नं सर्वं जगत् असत्यम् इति सिद्धम्। तर्हि एतावता किं सिद्धम्? एवं रूपेण वर्तमानः ज्ञानसुखात्मकः यः आत्मा व्यापकः वर्तते, बाधस्य अवधिस्थानं वर्तते, अधिष्ठानभूतः वर्तते, अयम् आत्मा सत्यः, ततः विलक्षणं जगत् तुच्छं मिथ्या इति श्लोकः अत्र परिसमाप्तः। अन्तिमः श्लोकः।
प्रश्नः क्रियते। यदि प्रश्नः कः क्रियते नाम सम्यक् प्रश्नः अस्ति। एवं रूपेण जगत् सत् वा असत् वा विकल्प्य दूषणं क्रियते। जगत् सत् चेत् तस्य मिथ्यात्वं कथं भवता प्रतिपाद्यते? सत् चेत् तस्य मिथ्यात्वं न स्यात्। जगद् असत् वा, असतः अपि निषेधः कर्तुं न शक्यते। असतः अपि निषेधः कर्तुं न शक्यते, सतः अपि निषेधः कर्तुं न शक्यते। तर्हि जगत् सत् इति पक्षः चेदपि भवता निषेधः कर्तुं न शक्यते, असत् इति पक्षेपि निषेधः कर्तुं न शक्यते। तर्हि जगतः निषेधः कथं भवता क्रियते इति प्रश्नः क्रियते अत्र। तदेव लिखन्ति, ननु सर्वस्य जगतः तुच्छत्वे असत्त्वे। अत्र इदं चिन्तनीयम्, असत्त्वम् अस्ति, अत्यन्तम् असत्त्वं जगतः इति वयं न वदामः। प्रश्न अवसरे तु इदं गोपयित्वा प्रश्नः कर्तव्यः। उद्घाटनकाले तु असत्त्वमित्यस्य अत्यन्तम् असत्त्वमित्यर्थो न, सदसद् विलक्षणत्वरूपं मिथ्यात्वरूपम् असत्त्वम् एव तत्र विवक्षितमिति पश्यामः। ननु सर्वस्य जगतः तुच्छत्वे तन्निषेधेन आत्मतत्त्वप्रतीतिर्न स्यात्। किमर्थं? भवता किमुक्तं? जगतः तुच्छत्वप्रतिपादनेन, जगतः निषेधनेन आत्मा प्रतीयते इति भवता उक्तं पूर्वश्लोके। इदं सम्यक् न। किमर्थं? तुच्छं व्याहतिः इयं भवति, न हि शशविषाणं निषिध्यते। तुच्छं शशविषाणं निषेधयोग्यं न भवति। तद्वदेव जगत् तुच्छं चेत् तन्निषेधयोग्यं न भवति। तर्हि निषेधद्वारा आत्मतत्त्वं प्रतिपाद्यते इति भवता उच्यते, तत् सम्यक् न इति पुनः प्रश्नः क्रियते। एकस्मिन् प्रश्ने आक्षेपः, प्रश्नः न आक्षेपः, साक्षात् आक्षेपः अस्ति। क्वचित् प्रमितं क्वचित् निषिध्यते इति न्यायात्। इदमपि क्वचित् ज्ञातम् अनन्तरं निषिध्यते। प्राप्तिपूर्वकः अज्ञातस्य निषेधः कर्तुं न शक्यते, प्राप्तिरपेक्षिता अनन्तरमेव निषेधः कर्तुं शक्यते इति तदेव। तर्हि इदमेव लिखन्ति, तथा च निषेध अनुपपत्या एव न जगत् तुच्छम्। तर्हि जगत् तुच्छं न। यदि जगत् तुच्छं स्यात् तर्हि निषेधोऽपि न स्यात्। निषेधः क्रियते तस्मात् जगत् तुच्छं न इति आक्षेपः एवं रूपेण क्रियते। तस्य समाधानार्थमेव जगतः तुच्छत्वं, जगत् किं ब्रह्मणि वर्तमानाः धर्माः एव तुच्छाः सन्ति, जगतः विषये किं वक्तव्यम् इति श्लोकम् अवतारयति ग्रन्थकारः। न चैकं तदन्यत् द्वितीयं कुतः स्यात्, न वा केवलत्वं न चाकेवलत्वं, न शून्यं न चाशून्यम् अद्वैतकत्वात् कथं सर्ववेदान्तसिद्धं ब्रवीमि इति। समीचीनमस्ति। तर्हि अत्र आरभ्यते न चैकम् इति। एकम् इत्यनेन एकत्वसङ्ख्यायोग्यं विवक्षितं। तत् ब्रह्म एकं न इत्युक्ते एकत्वरूपसङ्ख्यायाः आश्रयः न भवति इति। न चैकमिति एकत्वसङ्ख्यायोग्यं योग्यैकम् इति। एकत्वसङ्ख्यायोग्यम् एकम् इति उच्यते। एकं न भवितुमर्हति। संख्या गुणः ब्रह्मणि नास्ति इति वक्तुम् इच्छन्ति। तदपेक्षा बुद्धिजन्य द्वित्वसङ्ख्यायोगी द्वितीयम्। यदि एकमेव न भवति, एकत्वसङ्ख्यायाः एव आश्रयः, अपेक्षा बुद्धिः तेन जायमानं द्वित्वं तद्योग्यं वस्तु द्वितीयमिति उच्यते। द्वितीयं कथं स्यात्? यद् एकं भवितुं योग्यं तस्यैव द्वितीय इति व्यवहारः कर्तुं शक्यते। अतः द्वितीयमपि न भवितुमर्हति इति श्लोके। न चैकं तदन्यत् द्वितीयं कुतः स्यात्? यदि तत् एकमपि न वक्तुं शक्यते तर्हि द्वितीयम् इति कथं वक्तुं शक्यते? नास्ति इति। ततः एकाभावे द्वितीयं कुतः स्यात्? द्वितीयं च तृतीयादीनाम् उपलक्षणं। द्वितीयमिति मात्रं न, तृतीयं चतुर्थं पञ्चमं किमपि न स्यादिति। इदानीं पुनः भवतां प्रश्नः आयाति, ननु श्रुतिः वदति एकमेव द्वितीयमिति। तर्हि श्रुत्या एकत्वं प्रतिपाद्यते, भवता निषिध्यते, एकत्वं नास्ति इति उच्यते। इदं विरुद्धं भवति खलु, श्रुतिविरुद्धं भवान् कथयति। अत्र उच्यते
ननु एकमेव अद्वितीयमिति श्रुत्या एकत्वं प्रतिपाद्यते नेत्याह न प्रतिपाद्यते एकत्वं मया कुत्र उक्तम् एकत्वम् उच्यते इति तदेव किं लिखन्ति न वा केवलत्वमिति न वा केवलत्वं केवलत्वमपि नास्ति इति श्लोकेऽस्मिन् निरूप्यते केवलत्वं नाम एकत्वम् एकत्वं नास्ति इति किमर्थम् एकत्वं नास्ति तस्य अविद्यात्मकत्वात् अविद्यात्मकस्य सर्वस्य मिथ्यात्वे सिद्धे किमपि नास्ति एकमपि नास्ति ब्रह्मणि एकत्वमपि नास्ति इति तर्हि प्रश्नः कर्तव्यः यदि श्रुत्या ब्रह्मणः एकत्वं न प्रतिपाद्यते तर्हि प्रत्यक्षादि प्रमाणेन आत्मनां बहुत्वं ज्ञायते अतः आत्मनां बहुत्वं स्यात् चैतन्यस्य बहुत्वं स्यात् इति प्रश्ने न च अकेवलत्वम् अकेवलत्वं बहुत्वमपि नास्ति इति वदामः तद् लिखन्ति केवलत्वम् एकत्वं न तस्य अविद्यात्मकत्वात् यदि आत्मनः एकत्वं श्रुत्या न प्रतिपाद्यते तर्हि प्रत्यक्षादि प्रमाणवशात् अनेकत्वम् एव स्यात् इति नेत्याह न च केवलत्वम् इति श्लोके उक्तम् अकेवलत्वम् अनेकत्वम् इत्यर्थः तर्हि अनेकत्वमपि नास्ति प्रथमतः पश्यामः एकं न भवति यतः द्वितीयं न भवति एकत्वं नास्ति बहु किम् अनेकत्वं नास्ति तथा तर्हि सर्वं नास्ति खलु एकमपि न अनेकमपि न चेत् शून्यं स्यात् इति अत्र पुनः प्रश्नः क्रियते तस्य समाधानं क्रियते तर्हि सर्वप्रतिषेधात् शून्यत्वमेव स्यात् नेत्याह न शून्यमिति शून्यमपि न तदेव किमर्थं शून्यं न भवति श्रुतिः वदति असन्नेव स भवति असत् ब्रह्मेति वेद चेत् यदि ब्रह्म असदिति जानाति तर्हि सः असन् भवति अस्ति ब्रह्मेति चेत् वेद सन्तमेनं ततो विदुरिति यदि ब्रह्म सदिति जानाति तर्हि सद् भवति तर्हि अत्र श्रुतिषु ब्रह्मणः स्वरूपम् उक्तमस्ति स्वरूपस्य निरूपणादेव शून्यं न भवितुमर्हति शून्यस्य स्वरूपं न निरुच्यते शून्यस्य स्वरूपं निरुपक्तुमेव न शक्यते श्रुतिषु ब्रह्मणः स्वरूपं निर्दिश्यते इति कृत्वा ब्रह्म शून्यं भवितुं नार्हति इति वक्तुम् इच्छन्ति इतोपि सत्यं ज्ञानमनन्तं ब्रह्म सदैव सौम्येदमग्र आसीत् इत्युपक्रम्य ऐतदात्म्यमिदं सर्वं तत्सत्यं स आत्मा तत्त्वमसि इति श्रुत्यादिभिः सत्यत्व प्रतिपादनात् प्रथमो हेतुः शून्यत्वाभावे प्रथमो हेतुः सत्यत्व प्रतिपादनात् सर्वभ्रमाधिष्ठानत्वात् द्वितीयः हेतुः सर्वबाधा अवधित्वाच्च अयं तृतीयः हेतुः तर्हि इदानीं पुनः प्रश्नः क्रियते तर्हि सत्यत्व ज्ञानत्वादि धर्मवदपि स्यात् यदि ब्रह्मणि भवता सत्यत्वं प्रतिपाद्यते ज्ञानत्वं प्रतिपाद्यते तर्हि ब्रह्मणि सत्यत्वमिति कश्चन धर्मः स्यात् ज्ञानत्वमिति धर्मः स्यात् इति कृत्वा लिख्यते न चाशून्यमिति तत् सत्यत्वधर्मवदपि न भावरूपमपि न अभावरूपं तु न भवति शून्यरूपं न अशून्यमपि न इत्युक्ते ब्रह्मणि उच्यमानः यः सत्यत्वधर्मः सः अपि ब्रह्मणि न वर्तते निर्धर्मकं ब्रह्म ज्ञानत्वमपि ब्रह्मणि न वर्तते इति ज्ञानस्वरूपं ब्रह्म ज्ञानत्ववत् ब्रह्म इति अर्थो न ज्ञानस्वरूपं ब्रह्म ब्रह्मणि पुनः किञ्चित् अवच्छेदकं वा विशेषणं वा किञ्चित् न वर्तते इत्यर्थः तदेव तर्हि सर्वधर्मशून्यम् इत्यर्थः अशून्यमित्यस्य सर्वधर्मशून्यम् इति साक्षादर्थः प्राप्यते इदानीं प्रश्नः क्रियते एकमद्वितीयमिति पदद्वयेन सर्वप्रतिषेधेपि एव कारेण धर्मी धर्मभावादि भेद प्रतिषेधात् तर्हि अत्र इदं सर्वं प्रसिद्धमेव एकमेवाद्वितीयम् इति एकस्यैव वस्तुनः प्रतिपादनार्थं पदत्रयं किमर्थम् अपेक्षितम् एकमिति पर्याप्तम् अद्वितीयमित्यस्य सोऽर्थः तर्हि एवकारेण किं व्यवच्छिद्यते एवकारेण धर्मधर्मी भावः अस्ति भावरूपः यः भेदः ब्रह्मणि आगतः सः निषिध्यते एकत्वम् अद्वितीयत्वं तस्मिन् ब्रह्मणि तर्हि एकत्वं धर्मः अद्वितीयत्वं धर्मः धर्मी ब्रह्म तर्हि धर्मधर्मी भावमादाय
एतयोर्भेदः स्यात् ततश्च अद्वैतं न स्यात् इत्याद्याशंकाः न भवेयुः इति कृत्वा श्रुतिः एवकारं वदति। एकमेव अद्वितीयम् इति वदन्ती श्रुतिः भेदसामान्यस्य निषेधं करोति। स्वगतः भेदः, सजातीयभेदः, विजातीयभेदः कोऽपि भेदः नास्ति इत्यर्थः। सर्वत्र हेतुमाह इति तदेव अद् किम् अद्वैतकत्वादिति। इदानीम् अद्वैतकत्वात् इदम् अद्वैतकत्वात् अद्वैतकत्वात् इदम् अस्ति, शून्यं न भवितुमर्हति एवं रूपेण उच्यते। तद् लिखन्ति अद्वैतकत्वादिति पदस्य कोऽर्थः द्विधा इदं द्वैतं तस्य भावः द्वैतं तदुक्तं वार्तिके द्विधा इतं द्विधेदं द्वैतमित्याहुः तद्भावो द्वैतमुच्यते। द्वैतमित्यस्य द्वयमित्यर्थः, भिन्नमित्यर्थः। न विद्यते द्वैतं द्विधा भावः यत्र तदद्वैतम् इत्यक्षरार्थः। नाम यत्र नानात्वं न भवति, भेदाः न भवन्ति अद्वितीयम् इत्यर्थः। श्रुतिः वदति सलिलः एको द्रष्टा द्वैतः इति। द्रष्टा अद्वैतः इति श्रुतिः अद्वैतः इति प्रतिपादयति। प्रतियोगिज्ञानस्यैव इदानीम् अद्वैतकत्वात् नाम इदं सर्वं निरूप्य किं वक्तुमिच्छन्ति? अत्र एवं चिन्तनीयम्, अभावबुद्धिं प्रति प्रतियोगिज्ञानं कारणम् इत्येव कार्यकारणभावः समीचीनः। अभाव प्रति प्रमा क्षम्यताम् अभाव ज्ञानं प्रति प्रतियोगी प्रमा इति नियमः न कर्तव्यः इति वक्तुम् इत्येन अभावबुद्धौ कारणत्वात् द्वैतस्य च अनिर्वचनीयत्वाङ्गीकारेण च प्रत्यक्षादिवेद्यत्वात् निषेधोपपत्तिः। प्रश्नः कः कृतः आसीत्? निषेधः वक्तुं न शक्यते इति। प्रमितस्य निषेधः कथं क्रियते इति तेन उक्तं। प्रमितस्य निषेधः न कर्तुं शक्यते इति केन उक्तं? कर्तुं शक्यते। भ्रमप्रमा साधारणं ज्ञानं तत् प्रमितमिति तत्र अबाध्यत्वरूपं प्रमा विषयत्वं तेषां नास्ति इति। अबाध्याः पदार्थाः ते न भवन्ति, व्यवहारदशायाम् अबाध्याः इति मात्रेण पर्याप्तं, तावदैव तेषां निषेधः वक्तुं शक्यते। अतः एतेषां निषेधः सर्वस्य घटपटाद्येः निषेधः कर्तुं शक्यते इत्यर्थः प्राप्तः। तर्हि ईदृशम् आत्मतत्त्वम् अत्यन्तं सुलभेन ज्ञातुं शक्यते। अभाव बुद्धिं किं तदभावः प्रतियोगिज्ञानं प्राप्तम् अभावज्ञानं सुलभेन प्राप्तुं शक्यते चेत् एतादृशम् आत्मानं भवान् अङ्गुलिनिर्देशेन दर्शयतु इति। तर्हि एतादृशः आत्मा अङ्गुलिनिर्देशनेनैव प्रतिपाद्यताम् अयमात्मा इति उच्यतां न वक्तुं शक्यते। नेत्याः कथं ब्रवीमि? श्लोके अस्ति कथं ब्रवीमि इति। कथं सर्ववेदान्तसिद्धं ब्रवीमि इति। किमर्थम्? अद्वैतकत्वेन वागविषयत्वात् अयं किं शब्दस्य विषयो न भवति। तदेव लिख्यते अवचेनेनैव प्रोवाच यतो वाचो निवर्तन्ते अप्राप्य मनसा सह न विज्ञातेर्विज्ञातारं जानीयाः विजानीयाः इति। तर्हि आत्मा इदमित्थमिति रूपेण न ज्ञातुं शक्यते। नाम आत्मा एवं रूपेण प्रदर्शयितुं न शक्यते। शब्दप्रमाणस्यपि आत्मा विषयो न भवति इत्यर्थः। वेदान्तस्यापि आत्मा विषयो न भवति इत्यर्थः। इदानीं पुनः सः प्रश्नः भवद्भिः प्रथम अध्याये तृतीय अधिकरणे शास्त्रयोनित्वं प्रतिपाद्यते ब्रह्मणः। ब्रह्मणि वेदान्तः प्रमाणम्। अत्र च उच्यते वेदान्तः न प्रमाणं, वेदान्तस्य विषयः ब्रह्म न भवति इति उच्यते। परस्परं विरुद्धम् उच्यते खलु। कथं वेदान्तानां प्रामाण्यं भवता निरूप्यते इति। तर्हि वयम् इदं न वदामः ब्रह्म प्रतिपादनार्थं वेदान्तः न अपेक्षितः। ब्रह्म आवरणं यत् अज्ञानं तन्निवृत्त्यर्थं वेदान्तः अपेक्षितः, तावदैव तस्य प्रामाण्यम् इति वयं चिन्तयामः इति ग्रन्थकारः स्वयम् उत्तरं प्रयच्छन्ति। वागविषयत्वे वेदान्तानां कथं तत्र प्रामाण्यमिति चेत् अविषयत्वेऽप्यात्मनि तदाकारवृत्तिमात्रेण तदविद्यानिवर्तकत्वादित्याह। तर्हि तदाकार तद् किं आवरक यद् अज्ञानमस्ति तस्य निषेधम् उत तस्य निवृत्तिं कृत्वा वेदान्तानां प्रामाण्यं वक्तुं शक्यते इति। अतः उच्यते सर्ववेदान्तसिद्धमिति। इदं तस्य अविषयत्वं कथं ज्ञातम्? अविषयत्वं ज्ञातं श्रुत्यां ज्ञातं। यस्या मतं तस्य मतं मतं यस्य न वेद सः
अविज्ञातं विजानतां विज्ञातम् अविजानताम् इति। यः ब्रह्म मया ज्ञातम् इत्युक्ते ब्रह्म ज्ञेयम् इति वदति, सः ब्रह्म न ज्ञातवान् इत्यर्थः। ब्रह्म ज्ञेयं न इति यः जानाति स एव जानाति इति श्रुतेरर्थः। एतेन ब्रह्मणः अविषयत्वम् उक्तं भवति इति। यन्मनसा न मनुते येनाहुर्मनोमतं तदेव ब्रह्मत्वं विद्धि इति। आत्मन किं मनसः यः विषयो न तदेव ब्रह्मत्वं विद्धि इति अत्र अर्थः उक्तः। इत्यादिः अविषयत्वम् आत्मनो दर्शयति, इत्यादि श्रुतिः अविषयत्वम् आत्मनो दर्शयति इति। तदेवं वेदान्तवाक्यजन्य अखण्डाकार वृत्त्या अविद्यानिवृत्तौ परमानन्दरूपः सन् कृतकृत्यो भवति इति सिद्धम्। एवं रूपेण वेदांत वाक्येन जन्याया अखंडाकार अंतःकरण वृत्तिः तया अंतःकरण वृत्त्या अविद्यायाः निवृत्तिर्यदा भवति तदानीं स्वयमेव अयं प्रकाशते, तदर्थं प्रमाणापेक्षा पुनः नास्ति इति। अतः इदं सर्वम् उक्तम्। प्रायः अत्र पाठः समाप्तः। इतोपि अस्ति वा? इतोपि अग्रे प्रायः नास्ति। अत्रैव पाठः समाप्तः। अन्ते चत्वारः श्लोकाः सन्ति खलु? अन्ते श्लोकाः सन्ति वा? के मया न स्तौमि तं पुस्तके व्यासमशेषमर्थं समग्रसूत्रैरपि यो बबन्ध विनापि तैः सङ्ग्रथिताखिलार्थं तं शङ्करं नौमि सुरेश्वरं च लघुरूपं। अत्र पुस्तके सर्वं व्याख्यानं मिलित्वा अस्ति, अतः न दृष्ट। अस्तु, चिन्तयामि। श्लोकः अस्ति, सत्यं श्लोकद्वयमस्ति। पठामि। श्लोकस्य सामान्यमर्थं कथयामि। चत्वारः भवन्ति अस्ति महोदय। चत्वारः खलु? चत्वारः श्लोकाः। आम्। अत्र पुस्तके तथा सम्यक् न दृश्यते। क्षणम्, अहम् अन्यत् PDF द्वारा पश्यामि। श्लोकः योऽनन्त वेदान्त चयेन सर्वम् अर्थं बभाषे ननुमस्तमीशम् इति प्रथमश्लोकः। एवं खलु? तत्र न स्तौमि तं व्यासमशेषमर्थं समग्रसूत्रैरपि यो बबन्ध विनापि तैः सङ्ग्रथिताखिलार्थं तं शङ्करं नौमि सुरेश्वरं च इति। आमाम्, अस्तु, एकनिमिषम्। न स्तौमि तं व्यासमशेषमर्थं सम्यङ् न सूत्रैः अपि यो बबन्ध विनापि तैः संग्रथिता अखिलार्थं तं शङ्करं नौमि सुरेश्वरं च इति। सम्यक् श्लोकः अस्ति। न स्तौमि तं व्यासमशेषं न स्तौमि तं व्यासम्। अत्र एवं रूपेण उच्यते, तं व्यासं न स्तौमि, तस्य व्यासस्य नमस्कारं न करोमि। कीदृशः सः व्यासः? अशेषमर्थं सम्यक् न सूत्रैरपि यो बबन्ध। संपूर्णतया यावान् अर्थः वक्तव्यः सूत्राणि रचितानि चेदपि अशेषः अर्थः येन सम्यक् न उक्तः तादृशं व्यासं न नौमि इति। तर्हि कं नौमि? विनापि तैः सूत्रं विनैव तैः संग्रथिता अखिलार्थं विनापि तैः सूत्रैः विनापि संग्रथिता अखिलार्थं यावान् अर्थः सूत्रेण प्रतिपादनीयः तावान् अर्थः सूत्रेण विनैव यः योजितवान्
तं शङ्करं नौमि सुरेश्वरं च तादृशं शङ्करं सुरेश्वराचार्यं च नौमि इति। अत्र व्यासस्य निन्दायां तात्पर्यं न व्यासः एवं न कृतवान् इति तस्य नमस्कारः न क्रियते इति निन्दा न, अपि तु शङ्कराचार्याः वा सुरेश्वराचार्याः वा भगवत्पादाः वा अत्यन्तं सुललिततया व्यासेन उक्तं सङ्गृहीतवन्तः इति कृत्वा तेषां नमस्कारं करोमि इति। लघुरपि बह्वर्थवत् चिन्तामणिरिव निबन्धोऽयं मधुसूदनेन मुनिना विहितः गुणिनां विनोदाय इति। आदौ तु वदन्ति वेदान्तशास्त्रश्रवणालसानाम् इति, परन्तु अस्य ग्रन्थस्य यदा पठनं भवति तदानीं वेदान्तशास्त्रश्रवणालसः कोऽपि न भवति। ते गुणिनः भवन्ति, तेषां विनोदाय अयं ग्रन्थः रचितः इति किञ्चित् निरूपयितुम् इच्छन्ति, योजयामि। लघुरपि अयं ग्रन्थः लघुरपि शब्दतः लघुः चेदपि अर्थतः महान् वर्तते इति। बह्वर्थवत् शब्दतः लघुः अर्थतः चिन्त्यमाने अत्यन्तं महान् वर्तते। चिन्तामणिरिव निबन्धोऽयम् इति तथैव मधुसूदनेन मुनिना विहितः तेषां किम् अस्य ग्रन्थकर्तुः नाम, अस्य ग्रन्थस्य कर्तुः नाम गुणिनां विनोदाय। गुणिनः ये भवन्ति, ये विद्वांसः सन्ति, तेषां विनोदाय अयं ग्रन्थः मया निरूपितः इति। अस्तु। अनन्तरं स्वीयम् औद्धत्यं परिहरन्ति। अहं महान् वर्ते इति न निरूपयन्ति ते। किं वदन्ति? यदत्र सौष्ठवं किञ्चित् तद्गुरोरेव मे नहि, यदत्र सौष्ठवं किञ्चित् तन्ममैव गुरोर्नहि। यदत्र सौष्ठवं, यद् अत्र मया सम्यक् निरूपितमिति भवतां यद् भाति, सौष्ठवं भाति, सुष्ठुता भाति, तद् मम न, तद् मदीय गुरोः कारणतः अस्ति इति। मम कारणतः अत्र सौष्ठवं किमपि नास्ति इति। परन्तु अत्र ग्रन्थे यत्र कुत्रचित् भवताम् असौष्ठवम् इति भानं भवति, इदं सम्यक् नोक्तमिति भानं भवति, तद् मम कारणत एव, मम गुरोः दोषः तत्र नास्ति इति लिखन्ति। यदत्र सौष्ठवं किञ्चित् तद् गुरोरेव मे नहि, यदत्र सौष्ठवं किञ्चित् तन्ममैव गुरोर्नहि इति। अस्तु। इदमपि बहुयाचनया मया अयमल्पः बलभद्रस्य कृते कृतो निबन्धः। अयं बलभद्रः इति तेषां पुरस्तात् उपविशति यः अन्तेवासी, तस्य कृते अयं ग्रन्थः कृतः। बलभद्रः इति तेषां कश्चन शिष्यः, मधुसूदनसरस्वती आचार्याणां कश्चन शिष्यः। तेन बहु प्रार्थनं कृतम्, अतः मया अयं ग्रन्थः अयं निबन्धः कृतः इति। बहुयाचनया मया अयम् अल्पः बलभद्रस्य कृते कृतो निबन्धः इति। यत् अदुष्टमिहास्ति यच्च दुष्टं तदुदारा सुधियो विचारयन्तु। सम्यक् अत्र निरूपयन्ति। अत्र यद् अदुष्टमस्ति दुष्टं वा अस्ति, ये सुधियः ते विचारयन्तु, ये सुधियः ते विचारयन्तु। ये सम्यक् बुद्धिमन्तः तेषां विचारे अवसरो वर्तते, अन्येषां विचारे अवसरो न वर्तते इति वदन्ति। यत् अदुष्टम् इहास्ति यच्च दुष्टं तदुदाराः सुधियः, उदाराः भूत्वा ये ते विचारं कुर्वन्तु। इदं सम्यक् न वर्तते, इदं सम्यक् वर्तते इति विचारं कुर्वन्तु इति अत्र अयं ग्रन्थः समाप्यते। श्लोकार्थः आदौ शङ्करस्य नमस्कारः क्रियते। व्यासस्य नमस्कारम् अकृत्वा शङ्करस्य नमस्कारे किं कारणम् इत्यत्र सम्यक् हेतुरुक्तः। व्यासः सूत्राणि रचयित्वा अपि यावान् अर्थः तेन वक्तव्यः तद् वक्तुम् असमर्थः। सूत्रम् अरचयित्वैव शङ्कराचार्यैः सुरेश्वराचार्यैश्च सः अर्थः सङ्गृहीतः इति कृत्वा तेषां नमस्कारं करोमि इति प्रथमः श्लोकः। द्वितीयश्लोके तु स्वीयं किम् अयं लघुः अपि चेत् अयं ग्रन्थः अतीव बह्वर्थः मया अयं गुणिनां कृते कृतः, विनोदाय कृतः इति कस्मै ग्रन्थस्य उद्देश्यं, कः अत्र ग्रन्थाध्येता भवितुमर्हति, ग्रन्थस्य अधिकारी वा कः भवितुमर्हति, कः विनोदम् आप्तुं शक्नोति इत्यादि निरूपणं कृतं द्वितीयश्लोकेन। तृतीयश्लोकेन तु स्वीयम् औद्धत्यं परिहृतम्।
अहं महान् अस्मि इति तेषां भावः न वर्तते। चतुर्थे श्लोके ग्रन्थः किमर्थं कृतः, ग्रन्थनिर्माणे निमित्तम् उक्तं, बलभद्रस्य कृते अयं ग्रन्थः कृतः इति श्रीमत् परमहंस परिव्राजकाचार्य श्री विश्वेश्वर भगवत्पाद शिष्य श्रीमन् मधुसूदन मुनि विरचितः सिद्धांत तत्व बिंदु समाप्तः, सिद्धांत बिंदु समाप्तः इति। श्री गुरुभ्यो नमः। श्री शंकराचार्य नवावतारम विश्वेश्वरं विश्वगुरुं प्रणम्य वेदांत शास्त्र श्रवणालसानां बोधाय कुर्वे कमपि प्रयत्नम्। भवतां प्रश्नाः सन्ति चेत् प्रष्टुं शक्यन्ते, महान् कालः वर्तते इतोपि। अस्तु, एवं रूपेण दिनत्रयं यावत् पाठं कर्तुम् अवसरं प्रदत्तवतां सर्वेषां सिद्धान्तबिन्दुः इति कार्यशालायाः समायोजकान् अहं कार्तज्ञं विनिवेदयामि। अन्ये च ये श्रोतारः एतावत्पर्यन्तं क्षपया श्रुतवन्तः, तान् अपि ते अपि अत्र कार्तज्ञं तेषां कृते अपि कार्तज्ञं निवेदयामि। इतोपि अत्र दोषाः जाताः उत कुत्रचित् वेगः जातः चेत् तस्य समाधानार्थम् अस्माकं ग्रूप् वर्तते, तत्र भवन्तः प्रश्नं स्थापयन्तु। यथा कालं तेषां प्रश्नानां समाधानार्थम् अहं प्रयत्नं करिष्ये इति